ददातु विद्मतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शं नो अस्तु द्विपदे शं चतुष्पदे ओम शांति शांति मम आग्ने वर्चो विहवे स्वस्त्वयन्त्वेन्धानास्तनवं पुषेम मह्यं नमन्तां राजषट्वया दिक्षेन प्रदना जयेम मम देवा विहवे सन्तु सर्वा इन्द्रवन्तो मरुतो विष्णुरग्निः पूर्वोक्त एवं वनविशेषविशिष्टायां श्रीमान् स्मृतः गोत्रोद्भवस्य पूर्वोक्त एवं वनविशेषविशिष्टायां श्रीमान् श्रीमतः गोत्रोद्भवस्य नाभिल गोत्रोद्भवस्य महालक्ष्मी नामधेयस्य विष्णुकुल गोत्रोद्भवस्य महाजय नामधेयस्य विजय नामधेयस्य लीला नामधेयस्य किरण नामधेयस्य सह कुटुंबं ततः शनिशेट गोत्रोद्भवस्य चंद्रशेखर नामधेयस्य मंजुला नामधेयस्य साई वर्षिता नामधेयस्य सह कुटुंबं ततः प्राग बालस्य गोत्रोद्भवस्य यजमानस्य अनुराधा नामधेयस्य पुनःशिला गोत्रोद्भवस्य विनय पृथ्वी नामधेयस्य तेजश्री नामधेयस्य सह कुटुंबानं ततः मम अनुकोंडि सह कुटुंबानां सह बांधवानां क्षेमस्थैर्य धैर्य विजयाभय आयुः आरोग्य अष्टैश्वर्याभिवृद्ध्यर्थं धनकनक वस्तुवाहन सौख्यानुभव सिद्ध्यर्थं श्री पुण्यलिंगेश्वर स्वामी संपूर्ण अनुग्रह करुणा कटाक्ष वीक्षण सिद्ध्यर्थं अर्चन भोजान्ति करिष्ये ओम नमः शिवाय नमः महेश्वराय नमः जम्बवे नमः विनायकरे नमः शशिशेखराय नमः कट्वांगिने नमः श्रीविष्टाय नमः अंबिकानाथाय नमः श्रीकंठाय नमः भक्तवत्सलाय नमः भवाय नमः शर्वाय नमः श्रीकंठाय नमः उग्राय नमः कपालिने नमः अंधकासुराय नमः श्री पुण्यलिंगेश्वर स्वामी देवताय नमः नानाविध परिमलपत्र पुष्पपूजानिं समर्पयामि। అమ్మా నాన్న అనాథాశ్రమంలో జీవిస్తున్న 600 మంది అనాథులకు జరుగుతున్న నిత్యాన్నదానానికి మానవత్వంతో సాయమందించిన మీకు కృతజ్ఞతలు తెలుపుతూ మీరు మీ కుటుంబం ఎల్లవేళలా బాగుండాలని శ్రీ పుణ్యలింగేశ్వర స్వామిని సేవాశ్రమం వేడుకుంటుంది.